संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। आइए आज हम एक नवीन विषय सीखेंगे। नमो नमः। नमो नमः। संस्कृत भाषा शिक्षणे भवतां हार्दं स्वागतम्। वयं बहून् प्रश्नवाचक शब्दान् जानीमः। यथा अहम् इदानीं लिखामि। कुत्र, कति, कदा, कुतः, कथम्। एतेषां प्रयोगः कथं करणीयः इत्यपि वयं जानीमः। यथा भवान् कुत्र गच्छति? भवत्याः गृहे कति जनाः सन्ति? रामः कदा विद्यालयं गच्छति? गङ्गा कुतः प्रवहति? भवत्याः स्वास्थ्यं कथम् अस्ति इति। इदानीं भवन्तः एकैकं प्रश्नं पृच्छन्तु। इदानीम् एतेषु एकैकं प्रश्नवाचकम् उपयुज्य भवन्तः प्रश्नं पृच्छन्तु। भवती वदतु। विद्यालये कति छात्राः सन्ति? श्यामः कदा उत्तिष्ठति? गीता कदा अभ्यासं करोति? विमानं कथं गच्छति? पिता कदा कार्यालयं गच्छति? भवत्याः पुत्री कुत्र पठति? लोकयानं कदा अस्ति? उत्तमम्। रविः कथं पठति? भवान् कुतः आगच्छति? समीचीनम्। भवत्याः गृहं कुत्र अस्ति? गजः कथं गच्छति? गजः कथं गच्छति? गजः कथं गच्छति? एते सर्वे अपि प्रश्नार्थकाः इति वयं जानीमः। एतैः शब्दैः सह चित् इति योजयामः चेत् अनिश्चितार्थकत्वं सिद्ध्यति। चित् एतं योजयामः चेत् अनिश्चयार्थं बोधयति। यथा कुत्र इति प्रश्नार्थकः अस्ति। अत्र चित् योजयति चेत् कुत्रचित् रामः कुत्रचित् गच्छति। ग्रामं गच्छति, नगरं गच्छति, अरण्यं गच्छति। सः कुत्र गतवान् इति निर्दिष्टं न ज्ञायते। अतः अनिश्चयार्थः भवति। रामः कुत्रचित् गच्छति। वाहनं कुत्रचित् गच्छति। कतिचित् सः कति कदलीफलानि खादितवान्? सः कतिचित् कदलीफलानि खादितवान्। 7 खादितवान्, 8 फलानि खादितवान्, 10 फलानि खादितवान्, कतिचित् फलानि खादितवान्। कदा, कदाचित्।
कदाचित्। वृद्धः कदा उत्तिष्ठति? वृद्धः कदाचित् उत्तिष्ठति। 6 वादने उत्तिष्ठति, 7 वादने उत्तिष्ठति, 8 वादने उत्तिष्ठति। सः कदाचित् उत्तिष्ठति। मित्रं कदाचित् आगच्छति। सः प्रातः आगच्छेत्, मध्याह्ने आगच्छेत्, सायङ्काले आगच्छेत्। तस्य समयः निर्दिष्टः नास्ति। मित्रं कदाचित् आगच्छति। कुतः? कुतः चित्, कुतश्चित्। वदन्तु। एतत् पुस्तकं कुतः आनीतम्? आपणात् वा, ग्रन्थालयात् वा, गृहात् वा? कुतः इति न ज्ञायते। पुस्तकं कुतश्चित् आनीतं। कथम्? चित्। कथं चित्? कथञ्चित्। वदन्तु। कथञ्चित्। कर्मकरी कथं कार्यं करोति? कर्मकरी कथञ्चित् कार्यं करोति। समीचीनम् असमीचीनं वा कथं न ज्ञायते। अतः कर्मकरी कथञ्चित् कार्यं करोति। एकवारं सर्वे अपि वदन्तु। कुत्रचित्, कतिचित्, कदाचित्, कुतश्चित्, कथञ्चित्। अब आप समझ गए होंगे कि प्रश्नवाचक शब्दों के आगे चित लगाने पर वे अनिश्चयार्थक बन जाते हैं। जैसे कदा प्रश्नवाचक, कदाचित अनिश्चयार्थक, कति प्रश्नवाचक, कतिचित् अनिश्चयार्थक। इदानीम् एतेषु यस्य कस्यचित् उपयोगं कृत्वा भवन्तः वाक्यानि रचयन्तु। भवती वदतु। विवाहे बहुजनाः आगच्छन्ति। पुनः वदतु। विवाहे कतिचित् बहुजनाः आगच्छन्ति। बहुजनाः न आवश्यकाः। पुनः। विवाहे कतिचित् जनाः आगच्छन्ति। उत्तमम्। बन्धुः कदाचित् आगच्छति। बन्धुः कदाचित् आगच्छति। उत्तमम्। पर्णं कुत्रचित् पतति। बालकः कुत्रचित् क्रीडति। वृद्धः कथञ्चित् चलति। मन्त्रिवर्यः कदाचित् प्रत्यक्षः भवति। अहं कथञ्चित् वाक्यं वदामि। घटीं कुतश्चित् आनीतवान्। मम उपनेत्रं कुत्रचित् अस्ति। उच्चैः वदतु। मम उपनेत्रं कुत्रचित् अस्ति। मनः कुत्रचित् भ्रमति। वृष्टिः कदाचित् भवति। अत्र एकं पत्रम् अस्ति। एतस्य साहाय्येन वयं वाक्यानि वदामः। रिक्ते स्थाने एतेषु एकस्य, द्वयोः वा त्रयाणां वा योजनेन वयं वाक्यानि वक्तुं शक्नुमः। यथा सः अत्र आगच्छति, सः कदाचित् अत्र आगच्छति। भवती वदतु। सः कुतश्चित् अत्र आगच्छति। सः कथञ्चित् अत्र आगच्छति। उत्तमम्।
द्वितीयवाक्यं पठामः। गृहे स्थापितवान्। गृहे कथञ्चित् स्थापितवान्। उत्तमम्। गृहे कदाचित् स्थापितवान्। गृहे कुत्रचित् स्थापितवान्। शीतवायुः आगच्छति। शीतवायुः कुत्रचित् आगच्छति। पुनः वदतु। शीतवायुः कुत्रचित् आगच्छति। शीतवायुः कदाचित् आगच्छति। पुनः वदतु। शीतवायुः कदाचित् आगच्छति। शीतवायुः कुतश्चित् आगच्छति। उत्तमम्। किमपि वस्तु अस्ति, एकः वदति तत्रैव स्थापयतु। वदतु। तत्रैव कुत्रचित् स्थापयतु। तत्रैव कुतश्चित् स्थापयतु। तत्रैव कुतश्चित् स्थापयतु। समीचीनम्। तत्रैव कथञ्चित् स्थापयतु। उत्तमम्। भवतः गृहम् आगमिष्यामि। वदतु। कदाचित् भवतः गृहम् आगमिष्यामि। अहम् अपघातात् रक्षितः। कतिचित् अहम् अपघातात् रक्षितः। न, कतिचित् योजयितुं न शक्यते। सर्वाणि रूपाणि अपि योजयितुं न शक्यते। भवती अन्यत् योजयतु। कदाचित् अहम् अपघातात् रक्षितः। कुत्रचित् अहम् अपघातात् रक्षितः। कथञ्चित् अहम् अपघातात् रक्षितः। उत्तमम्। देशे कोलाहलः प्रचलति। भवती वदतु। देशे कदाचित् कोलाहलः प्रचलति। उत्तमम्। भवती वदतु। देशे कुत्रचित् कोलाहलः प्रचलति। उत्तमम्। देशे कुतश्चित् कोलाहलः प्रचलति। एषा वार्ता श्रुता मया। कुतश्चित् एषा वार्ता श्रुता मया। उत्तमम्। कदाचित् एषा वार्ता श्रुता मया। पुनः वदतु। कदाचित् एषा वार्ता श्रुता मया। इदानीम् अहं कानिचन वाक्यानि वदामि। भवन्तः एतेषु एकैकं योजयित्वा तद्वाक्यं पुनरुच्चारयन्तु। यथा बालकः पठति। अच्युतः फलानि खादति। सेवकः कार्यं करोति। वाहनम् आगच्छति। अलसः उत्तिष्ठति। समीचीनम्। भवन्तः एतेषां रूपाणां प्रयोगं सम्यक् ज्ञातवन्तः। किम् इत्यपि एकः प्रश्नार्थकः अस्ति इति भवन्तः जानन्ति। किं शब्दस्य त्रिषु लिङ्गेषु अपि रूपाणि जानन्ति एव। कः इति पुल्लिङ्गे, का इति स्त्रीलिङ्गे, किम् इति नपुंसकलिङ्गे। एवम् एतेषाम् अपि चित् योजयितुं शक्नुमः। यथा किं चित्, किञ्चित्। अहं किञ्चित् पुस्तकं पठामि। अत्र अहं स्वल्पं पुस्तकं पठामि। स्वल्पम् इत्यपि अर्थे अस्ति। अहं किञ्चित् पुस्तकं पठामि, किमपि पुस्तकं पठामि। रामायणं पठामि,
महाभारतं पठामि, अहं किमपि पुस्तकं पठामि, अहं किञ्चित् वाक्यं वदामि, अहं किञ्चित् दर्शनं पठामि, बौद्धदर्शनं, शाङ्करदर्शनं, चार्वाकदर्शनं, किमपि दर्शनं पठामि। कः चित् कश्चित् मार्गे कश्चित् गच्छति, कः गच्छति तस्य नाम न जानामि, तस्य परिचयः नास्ति, अतः मार्गे कश्चित् गच्छति। मम गृहम् आगतवान्, कश्चित् आगतवान्, कः इति अहं न जानामि, कश्चित्, काचित्, काचित्। तत्र काचित् महिला गच्छति, का इति न जानामि, काचित् महिला गच्छति। किम शब्द के रूपों के आगे चित्त जोड़ने से वे भी अनिश्चयार्थक बन जाते हैं। अहं वाक्यानि वदामि, भवन्तः उचितं रूपं योजयित्वा वदन्तु। पुस्तकम् अस्ति, किञ्चित् पुस्तकम् अस्ति, नगरम् अस्ति, किञ्चित् नगरम् अस्ति, भाषणं भवति, किञ्चित् भाषणं भवति, नाटकं प्रचलति, किञ्चित् नाटकं प्रचलति, ग्रामः अस्ति, कश्चित् ग्रामः अस्ति, भिक्षुकः अटति, कश्चित् भिक्षुकः अटति, मार्गः अस्ति, कश्चित् मार्गः अस्ति, पुरुषः आगच्छति, कश्चित् पुरुषः आगच्छति, महिला पाकं करोति, काचित् महिला पाकं करोति, वृद्धा वदति, काचित् वृद्धा वदति, शिक्षिका पाठयति, काचित् शिक्षिका पाठयति, बालिका क्रीडति, काचित् बालिका क्रीडति, काचित् न काश्चित्। पुनः वदन्तु। काचित् बालिका क्रीडति। प्रथमा विभक्ति एक वचन रूप के आगे चित्त जोड़कर आपने अब तक अभ्यास किया। पुत्रा मे, भ्राता मे, स्वजना मे, गृहकलत्रवर्गो मे, पुत्रा मे, भ्राता मे, स्वजना मे, गृहकलत्रवर्गो मे, इति कृतमेमि शब्दं पशुमिव मृत्युर्जनं हरति, इति कृतमेमि शब्दं पशुमिव मृत्युर्जनं हरति, पशुमिव मृत्युर्जनं हरति। पुत्रा मे, भ्राता मे, स्वजना मे, गृहकलत्रवर्गो मे, इति कृतमेमे शब्दं पशुमिव मृत्युर्जनं हरति, इति कृतमेमे शब्दं पशुमिव मृत्युर्जनं हरति, पशुमिव मृत्युर्जनं हरति। सुभाषितस्य तात्पर्यम् एवमस्ति। सर्वदा मनुष्यः स्वार्थमेव चिन्तयति। मे पुत्राः,
मे भ्राता, मे स्वजनाः, मे गृहकलत्रवर्गः इति मे शब्दमेव उच्चारयति। सः मे शब्दम् उच्चारयन् पशुः इव तिष्ठति। यथा मे शब्दम् उच्चारयन्तं पशुं नयन्ति, तथैव मे इति वदन्तं मनुष्यमपि मृत्युः हरति। सुभाषित का अर्थ ये मेरे पुत्र हैं, ये मेरे भाई हैं, ये मेरे स्वजन हैं, ये मेरा परिवार है। इस प्रकार बकरी के समान मैं करता हुआ पशुतुल्य मनुष्य को मृत्यु अपने बाहों में घेर लेती है। संगमेशः नाम कश्चन रजकः आसीत्। सः प्रतिदिनं नदीं गत्वा शिलायाः उपरि उपविश्य वस्त्राणि प्रक्षाल्य आगच्छति स्म। सः यत्र उपविशति स्म सा शिला रजकशिला इत्येव निर्दिश्यते स्म ग्रामीणैः। अथ कदाचित् संगमेशः वस्त्राणि प्रक्षालयितुं नदीं गतवान्। सः यत्र उपविश्य वस्त्राणि क्षालयति स्म तत्र कश्चन सन्यासी नेत्रे निमील्य उपविष्टवान् आसीत्। संगमेशः सन्यासिनम् उद्दिश्य विनयेन निवेदितवान्, श्रीमन्, मया अत्र वस्त्रं प्रक्षालनीयम्। प्रतिदिनम् एतस्याः शिलायाः उपरि वस्त्राणि प्रक्षालयामि। भवान् यदि अन्यत्र उपविश्य ध्यानं करोति तर्हि अहम् उपकृतः भवेयम् इति। किन्तु सन्यासी तस्य वचनं निराकृतवान्। मौनेन सः पुनरपि नेत्रे निमील्य ध्यानं कर्तुम् आरब्धवान्। संगमेशः द्वित्रिवारं सन्यासिनं निवेदितवान्, तथापि सन्यासी तद् निराकृतवान्। पुनः कोपेन उक्तवान्, भो अपसर मानव अधम इति तर्जितवान्। तत् श्रुत्वा रजकस्य अपि कोपः आगतः। सः उक्तवान्, अपसर्तव्यं भवता, न तु मया। यदि भवान् स्वयं न अपसरति अहमेव भवन्तम् अपसारयिष्यामि इति। किं भवान् माम् अपसारयितुम् इच्छति? कियत् दार्ष्ट्यं भवतः! एषः अहं भवन्तं यथायोग्यं दण्डयिष्यामि इति क्रोधेन सन्यासी दण्डेन रजकं ताडयितुमेव उद्युक्तः अभवत्। एवञ्च द्वयोर्मध्ये युद्धमेव संवृत्तम्। रजकः दृढकायः आसीत्, सन्यासी तु बलशाली न आसीत्। अतः सः रजकस्य प्रहारं सोढुं शक्तः न अभवत्। अन्ते च सः अश्रूणि मोचयन् भगवन्तं प्रार्थितवान्, हे भगवन्, अहं भवन्तम् उद्दिश्य तपः करोमि, भवतः भक्तः अस्मि। एषः दुष्टः रजकः मां ताडयति। एतत् पश्यन्नपि भवान् एवं तूष्णीं स्थितः इति। तदा देवः अदृश्यरूपेण उपस्थितः सन् सन्यासिनम् उक्तवान्, सत्यं भवतः रक्षणं करणीयमेव, किन्तु कलहं कुर्वतोः भवतोः मध्ये वास्तविकः भक्तः कः इति मया न ज्ञायते। अतः इदानीं कस्य वा रक्षणं करणीयम् इति। सन्यासी भगवतः वचनं श्रुत्वा स्वस्य दोषं ज्ञात्वा लज्जितः अभवत्। सः संगमेशं क्षमां प्रार्थितवान्। अन्ते च संगमेशं आशिषा अनुगृह्य ध्यानार्थम् अन्यत्र गतवान्। कथायाः अर्थः ज्ञातः वा? नमो नमः। इसी के साथ यह पाठ समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद।